गजाननं भूतगणातिसेवितं कपित्थजम्बूबलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। अगजाननपद्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। मूषिकवाहनमोदकहस्ता चामरकर्णविलम्बितसूत्रा वामनरूपमहेश्वरपुत्र विघ्नविनायकपादनमस्ते। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं। नतेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नतादिकावधुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरे धरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय क्रन्दनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेशपञ्चरत्नमादरेण योन्महं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतां मदोषतां सुसाहिनीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपेति सोचिरात्. விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம். இந்த ஸ்தோத்திரமானது பீஷ்மாச்சாரியரால் தர்மபுத்திர முதலிய பலருக்கும் சொல்லப்பட்டது. மகாபாரத யுத்தம் முடிந்த பிறகு அர்ஜுனால் தயார் செய்யப்பட்ட சரதர்ப்பத்தில் இருந்து கொண்டு தர்மபுத்திர முதலிய பல பெரியோர்களும் கிருஷ்ண பரமாத்மாவும் கூட உட்கார்ந்திருந்து கேட்டுக்கொண்டிருக்கிறார்கள். பீஷ்மாச்சாரியர் சொல்கிறார்கள். இந்த விஷ்ணு சஹஸ்ரநாமத்துக்கு ஆதிசங்கரர் பாஷ்யம் கூட ஏற்றியுள்ளார். இந்த விஷ்ணு சஹஸ்ரநாமம் என்று விஷ்ணுவை மாத்திரம் சொல்வதாக அல்ல, இது சாட்சாத் பரம்பொருளை பரமாத்மாவை பற்றி சொல்வதாக அமைந்திருக்கிறது. பரமாத்மா சர்வ வியாபகமும் சர்வ வடிவமாகவும் எல்லா ரூபமாக இருக்கிறவர். அத்தனை ரூபங்களும் இதில் சொல்லப்பட்டிருக்கின்றன. அப்படி உசந்த ஒரு நூல் விஷ்ணு சஹஸ்ரநாமம். இதை படிப்பவர்களுக்கு எல்லா மங்களங்களும் கிடைக்கும். ஆனால் படிப்பதற்கு முன்பாக, நாமே படிப்பதற்கு முன்பாக இரண்டு ஸ்லோகங்களையாவது யார் படித்துக் கொண்டிருக்கிறார்களோ அவர் மூலமாக உபதேசமாக பெற்று பிறகு நாம் படித்தால் ஒரு பாரம்பரியத்தோடு சொன்ன புண்ணியம் கிடைக்கும். ஆகவே யார் முகமாவது இரண்டு ஸ்லோகங்களை கற்றுக்கொண்டு விஷ்ணு சஹஸ்ரநாமத்தை அனைவரும் படிக்கலாம். யஸ்ய ஸ்மரண மாத்ரேண ஜன்ம சம்சார பந்தனாத் விமுச்சதே நமஸ்தஸ்மி விஷ்ணவே பிரபவிஷ்ணவே என்று தர்மபுத்தர் கேட்கிறார். வைசம்பாயனர் சொல்லிட்டார். ஸ்ருத்வா தர்மான சேஷேண பாவனானி ச சர்வசா யுதிஷ்டிரசாந்தனவம் புனரேவ அபிபாஷத். யுதிஷ்டிருவாச்ச கிமேகம் தெய்வதம் லோகே கிம் வாப்யேகம் பராயணம் ஸ்துவந்தः கம் கமர்ச்சந்தः பிராப்னுயுர்மானவா சுபம். கோ தர்மः சர்வதர்மாணாம் பவதः பரமோ மதः கிஞ்சபன்முச்சதே ஜந்துः ஜன்ம சம்சார பந்தனாத் என்று எதை செய்தால் வாழ்க்கையிலிருந்து விடுபட முடியும் என்று கேள்வி கேட்டு அதற்கு பீஷ்மர் பதில் சொல்கிறார். அதுதான் விஷ்ணு சஹஸ்ரநாமம். ஜெகத் பிரபும் தேவதேவம் அனந்தம் புருஷோத்தமம் சுவன்னாம சஹசிரேண புருஷசததோத்சிதः தமேவ சார்ச்சே நித்யம் பக்தியா புருஷமவ்யயம் தியாயம் ஸ்துவன் நமஸ்யம்ச்ச யஜமானஸ்தமேவ ச அநாதிநிதனம் விஷ்ணும் சர்வலோகமகேஸ்வரம் லோகாத்யக்ஷம் ஸ்துவன் நித்யம் சர்வதுக்காதிகோ பவேத். பிரம்மண்யம் சர்வதர்மஜ்ஞம் லோகானாம் கீர்த்திவர்தனம் லோகநாதம் மகத்பூதம் சர்வபூதபவோத்பவம் ஏஷ மே சர்வதர்மாணாம் தர்மோ அதிகதமோ மதः. யத்பக்த்யா புண்டரீகாட்சம் स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽपि यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहं। यानि नामानि गुणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रसामाहृदयं तस्य शान्त्यर्थे विनीज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यां तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोः दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषि अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानिर्तिबीजं देवकी नन्दन सृष्टेति शक्तिः उद्भवः क्षोभणदेव इति परमो मन्त्रः। शङ्खवृन्दन्तिकी चक्रीति कीलकं शार्ङ्गधन्वा गदाधरे इत्यस्त्रं रथाङ्गवाणिरक्षोभ्य इति नेत्रं त्रिसामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकतेर्मौक्तिकानां मालाक्लृप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्कः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीया अरिनलिनगता शङ्खवाणिर्मुकुन्दः। भूः पादो यस्य नाभिः एत असुरलश्चन्द्रसौर्योचनेत्रे कर्णावाशासुरोद्योर्मुखमभिदहनो यस्य वास्ते मद्भिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यं त्रिभुवनोपुषं उष्णवीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भोवैरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशे वासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। शशङ्कचक्रं सकिरीटकुण्डलं सभीतवस्त्रं सरसीर्भेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं सरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्रानन्दं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी சத்யபாமாபியாம் சகிதம் கிருஷ்ணமாசிரயே. இப்போது முதல்தான் சஹஸ்ரநாமம் தொடங்குகிறது. இதுவரையில் சொன்னது பூர்வாங்கம். விஸ்வம் விஷ்ணுர்வஷத்காரः பூதபவ்யபவத் பிரபுः பூதகர்த்பூதபிருத்பாவः பூதாத்மா பூதபாவனः பூதாத்மா பரமாத்மா ச முக்தானாம் பரமாகதிः அவ்யயः புருஷः சாட்சி க்ஷேத்ரஜ்ஞோऽक्षர ஏவ ச योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुः भूदाधीनिद्रव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयः श्रीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मुनस्त्वष्टा स्तविष्ठस्थविरो ध्रुवः अग्राह्यशाश्वतकृष्णः लोहिताक्षप्रदर्दनः प्रभूतस्त्रिगुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो धुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशशरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्धः। सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितस्तमः मोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्योनिशिश्रवाः अमदशासुरस्थाणुः परारोहो महातवाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रंश चतुर्भुजः भ्राजुष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाद्यः अनघो विजयो जेता श्रेयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघशुचिरोज्जितः अतीन्द्रसङ्ग्रहः सर्गः धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृग्दृग् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धस्सुरानन्दः गोविन्दो गोविदाम्बतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतवाः पद्मनाभः प्रजापतिः अमृतः सर्वजित्सिंहः सङ्घाता सन्धिमान् स्थिरः अजो दुर्मर्षणस्तास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषोर्मिषश्चिरग्वी वाचस्पतिरुदारधीः अग्रणीग्रामणी श्रीमान् न्यायो नेता सुवीरिणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तननिवृत्तात्मा संवृतः सम्प्रवर्धनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वविभुः सत्कर्ता सत्कृतः साधुः जन्नुर्नारायणो नरः असङ्ख्ययो अप्रमेयात्मा विशिष्टशिष्टकृच्छविः सिद्धार्थसिद्धसङ्कल्पः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विवेकसुरसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बहुद्रूपः शिवविष्टः प्रकाशनः ओजस्तेजोदिरः प्रकाशात्मा प्रतावनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रां सुर्भास्करद्युतिः अमृतांशुर्भवो भानुः शशबिन्दुसुरेश्वरः औषधं जगदस्येतुः सत्यधर्मपराक्रमः भूतभव्यभुवन्नाथः पवनः पानोऽल्लः कामः कामहृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्तिगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदानन्दजिद् इष्टो विशिष्टश्चिष्टेष्टः शिखण्डीनरुषो वृषः क्रोधः क्रोधदुर्कर्ता विश्वभावरुमहीधरः अच्युतप्रेतप्राणः प्राणदो वासवानुजः अपानिदृष्टानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धर्मः धरतो वायुवाहनः वासुदेवो बृहद्भानुः आदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यजनेश्वरः अनुकूलस्य दावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरवृत् महर्धिरुद्धो वृद्धात्मा महाक्षोगरुडद्वयः अतुलशरभो भीमः समयज्ञो हविर्हवि सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोगतो मार्गः हेतुर्दामोदरः निवेदरो महाभागः वेगवानमिदाशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परर्धि परमस्पृष्टः तुष्टः पुष्टसुभेक्षणः रामो विरामो विरतः मार्गो नेयो न्योनयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरुधोक्षजः ऋतुर्सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दृष्टः विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो अनर्थो महाकेशः महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूः धर्मयूपो महामघ नक्षत्रमेव नक्षत्री क्षमः क्षामः समीहनः यज्ञयज्ञो मे यज्ञश्च कृतस्तत्र सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृदसुमुखसूक्ष्मः सुघोषसुहृदसुहृद् मनोहरो जितक्रोधः वीरबाहुर्विदारणः स्वापनस्सोषो व्यापी नैकात्मानैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मकृद्धर्मकृद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभश्च सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरोगो विदीर्गोक्ता ज्ञानगम्यः पुरातनः शरीरभूद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमोमृतः सोम पुरजित्पुरुषोत्तमः विनियोजे सत्त्वसन्तः दाशार्ह सात्वताम्पति जीवो विनीता साक्षी मुकुन्दोमितविक्रमः अम्बोनिधिरनन्तात्मा महोदृश्योऽन्तकः अजो महारिस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोनन्दनोऽनन्दः सत्यधर्मार्थविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवशस्त्रिदशाध्यक्षः महाशृङ्गकृतान्तकृते महावराहो गोविन्दः सुषेण कनकाङ्गदी वृक्षो कबीरो गहनः मुक्तश्चक्रगदाधरः मेधा स्वाङ्गोजितकृष्णः दृढः सङ्कृष्णोऽच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमालीहलायुधा आदित्यो ज्योतिरादित्यः सहिष्णुसप्तमः सुधन्वाखण्डपरशुः धारणो द्रुवणप्रदः दिविस्पृष्टदिव्यासो वाचस्पतिर्योनिजः त्रिसामासामगस्साम निर्वाणं भेष्ट्यं वृषक् सन्न्यासकृच्छमशान्तः निष्ठाशान्तिपरायणं शुभाङ्गशान्तिसृष्टा कुमुदः कुवलेशयः गोहितो गोपदीर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षयमगच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीमतिश्रीमदाम्बरः श्रीधश्रीशश्रीनिवासः श्रीनिधिश्रीनिभावनः श्रीधरश्रीकृश्रियः श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गः सदानन्दः नन्द्यज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सर्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वदश्चक्षुः अनीशः शास्त्रस्थिरः भूषो भूषणो भूतिः शोकशोकनाशनः अर्चिष्मानच्युतकुम्भः शुद्धात्मा शोधनः अनिरुद्धोपतिरुतः प्रद्युम्नोमृतविक्रमः कालनेमीर्हावीरः शौरिसूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशवाहरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्यो विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मगद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तौः स्तुतिस्तोतारणप्रियः पूर्णः पुरिदा पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थगुरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सर्वासुल्योल्लः दर्पः दर्पदो दृप्तः दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तशतमूर्तिः सदाननः योगोऽनेकस्तवः कक्षिं यत्तत्पदमुनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी हीरांशवसून्यो गदाजलजलच्छलः अमानीमान् दोमान्यो लोकस्वामी त्रिलोकदृगे सुमेधामेध्योधन्यः सत्यमेधाधराधरः तेजो विशोधिधरा सर्वशस्त्रप्रदाम्बरः प्रगृहो निगृहो व्यग्रो नेकष्टोपुङ्गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्ज्योतिर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरादिहा। शुभाङ्गो लोकसारङ्गः सन्त्वर्धनः निरकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः रत्नाभस्रोजनः अर्को वाडिसनशृङ्गी जयन्तस्तरुविजी सुवर्णमिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावलोल्लः अमृतांशो मृदुभूः सर्वज्ञः सर्वतोमुखः सुलभः सुवरसिद्धः सत्वजित् सत्वदावनः न्यक्रोधोधुम्बरोऽश्वत्थश्चाणूरार्धनिषूदनः सहस्राचि सप्तजिह्वा सप्तेदा सत्त्वानः अमूर्तिरणगोचिन्त्यो भयगद्भयनाशनः अणुर्बृहत्स्थूलो गुणभन्निर्गुणो महान् अधृतस्वरसास्यः पराक्वंशवंशवर्धनः भारकृतो योगी योगीशः आश्रवणश्रवणक्षामः सुवर्णो वायुवाहनः धनुर्ध्रोदन् वेदः दण्डोदमीदातमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यसत्यधर्मपरायणः अभिप्रायपर्यार्होर्हपरीकृत्पीरिवर्धनः विहाय स जद्गोति सुरुचिर्हुतभुः रविर्विलोचनसूर्यः सवितारविलोचनः अनन्तोऽभोक्ता सुगतो गृद्धः अनिर्वृण्णः सदामृषि लोकादृष्टान्मुद्बुधः सनात्सनातनतमः कपिलः कविर्यः स्वस्तिदस्वस्तिकरितस्ति स्वस्तिभक् स्वस्ति दक्षिणा अरौद्रकुण्डली चक्री विग्रम्योर्जितासनः शब्दादिकशब्दः श्रीशर्वरीकरः अरौद्रकुण्डली चक्री विग्रम्योर्जितासनः शब्दादिकशब्दः श्रीशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वपुर्नाशनः वीरः लक्षणसुन्दो जीवनः पर्यवस्थितः अनन्तरूपानन्तश्रीचिरमिन्निर्व्यापकः चतुरश्लोकभीरात्मा विदिशो व्याधोदिशः अनाधिर्भूर्भुवलक्ष्मीः सुवीरोरुचिलाङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिल्यो दाता पुष्पहासप्रजाग्रः ऊर्ध्वगसत्त्वदाचारः प्राणदप्रणवप्रणः प्रमाणं प्राणनिलये प्राणभुत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मूर्तिजलादिकः भूर्भुवः स्वस्तुरस्थानः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञस्य च आत्मैव निःस्वयं जातो वैखानः सामसायनः देवकिनसृष्टाक्षिदीक्षपावनाशनः शङ्खवृन्नन्दिगिचक्री शार्ङ्गतन्वागदाधरः रथाङ्गवाणिरक्षोभ्यः सर्वप्रहृणायतः सर्वप्रहृणायतोन्नम इति वनमालीगदीशाङ्गी शङ्खी चक्रे जनन्दगी श्रीमान्नारायणो विष्णुवासुदेवो रक्षतु वनमालीगदीशाङ्गी शङ्खी चक्रे जनन्दगी श्रीमान्नारायणो विष्णुवासुदेवो रक्षतु. இதுவரையில் சஹஸ்ரநாமம், இப்பொழுது ஃபலஸ்ருதி. இதீதம் கீர்த்தனீயஸ்ய கேசவஸ்ய மகாத்மனः நாம்னாம் சஹஸ்ரம் திவ்யானாம் அசேஷேண பிரகீர்த்திதம் ஏதம் ஸ்ருணுயா நித்யம் இஷ்டா விபர்கீர்த்தேத் நாசுபம் பிராப்னுயாத் கிஞ்சித் சோமுத்ரேஹ ச மானவः வேதாந்தகோ பிராமணः ஸ்யாத் க்ஷத்ரியோ விஜயீ பவேத் வைஸ்வத்ர ஸ்யாத் க்ஷூத்ர சுகமவாப்னுயாத் धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी जार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमाने सुदोत्थाय सुजिस्तकृतमानसः सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत्. यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं विन्दति भवत्यरोगोदितमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बुद्धो मुच्यते बन्धनात् भयान्मुच्यते भीतस्तु मुच्येतापन्नापदः दुर्गाणि यदित्यासुः पुरुषपुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मृत्युः वासुदेवपरायणः सर्वपापशुद्धात्मयादि ब्रह्मसनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्ममुक्तिजराव्यादि भयं नैवोपजायते. इमं स्तोमदीयानः श्रद्धाभक्तिसमन्वितः युज्येदात्मा सुगच्छान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे. यौ सुचन्द्रार्कनक्षत्रखण्डिशो भूर्महोरिधिः वासुदेवस्य वीर्येण विदधानि महात्मनः सहस्रासुरगन्धर्वं सयक्षुरराक्षसं। जगद्वशे वर्तेत कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं तद्धिः वासुदेवात्मकान्यहुः क्षेत्रं क्षेत्रज्ञाविच सर्वागमानामाचार प्रथमोपरिकल्प्यते। आचार प्रभो धर्मः धर्मस्य प्रभुरुच्युतः ऋषेः देवाः महाभूतान् धातवः लिङ्गमाञ्जङ्गमं देवं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथक् भूतान्येकशः त्रीन् लोकान् व्यापि भूतात्मा भुङ्क्ते विसुभगव्यः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तनं पठेति चेत् पुरुषश्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमयं देवं जगतः प्रभुं भजन्ते पुष्कराक्षं नदीयान्ति पराभुं नदीयान्ति पराभुवन्नमीति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामुनभक्तानां त्राता भो जनार्दन। श्रीभगवानुवाच ओमां नाम सहस्रेण शोधिमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतेव न संशयः स्तुतेव न संशयोऽन्नमीति। व्यासोवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तु अन्नमीति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डिते नित्यं शोधुमिच्छाम्यहं प्रभो। ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामरानने श्रीराम नामरानोन्नमीति। ब्रह्मोवाच नमोस्ताय सहस्रमूर्ते सहस्रपादाक्षरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगुधारणे नमः सहस्रकोटिगुधार नमोन्नमीति। सञ्जीवाच यत्र योगेश्वर कृष्ण यत्र वासो रुद्रः तत्र श्रीर्विजयो बुद्धिर्ध्रुवानीतिर्मतिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः परिवास्ते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्तावषण्णाशिद्राष्टमीदाः घोरेषु व्याच वर्तमानाः सङ्कीर्तनारायणशब्दमात्रं दुःखासु न भवन्तु। कायेन वाचा मनसेन्द्रियैः वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि इति विष्णुसहस्रनाम स्तोत्रं सम्पूर्णम्। ஆபதோத்தார ஸ்தோத்திரம். வீட்டை விட்டு வெளியே செல்லும் பொழுதும் கஷ்டங்கள் வரும்பொழுதும் பயங்கள் வரும்போதும் இந்த ஸ்லோகத்தை சொல்லிக்கொண்டால் நல்ல பலன் கிட்டும். ஆபதாம் அபஹர்த்தாரம் தாத்தாரம் சர்வசம்பதாம் லோகாபிராமம் ஸ்ரீராமம் பூயோ பூயோ நமாம்யஹம். ஆர்த்தானாமார்த்திஹந்தாரம் பீதானாம் பயநாசனம் விஷதாம் காலதண்டம் தம் ராமச்சந்திரம் நமாம்யஹம். அக்ரதபுருஷ்டதச்சைவ பார்ஸ்வதச்ச மகாபலு ஆகர்ணபூர்ணதன்வானு ரட்சேதாம் ராமலக்ஷ்மணோ சன்னத்த கவசீகட்கி சாஹ்வானதரோ யுவா கச்சன் மமாகிருதோ நித்யம் ராமः பாதுசலக்ஷ்மணः. நமः கோதண்டஹஸ்தாய சந்தீகிருதசராய ச खण्डिताखिलदैत्याय रामायापन्निवारणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पते नमः। अच्युतानन्द गोविन्द नामोच्चारणभेष्ट्यात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम्। सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न दैवं केशवात् परं। शरीरे जर्जरीभूते व्याधिग्रस्ते क्लेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। आलोट्य सर्वशास्त्राणि विचारि च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदपृष्ठं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। ஆபதோத்தார சம்பூர்ணம். குழந்தைகள் ஒவ்வொருவரும் கிருஷ்ண பரமாத்மாவுடைய அனுகிரகத்தை அடைவதற்கு ஸ்லோகங்கள். வசுதேவ சுதம் தேவம். कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्काशं हारनूपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिच्छावचूडाङ्गं कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपद्राक्षं नीलजीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं। रुक्मणीकेलिसंयुक्तं पीताम्बरशुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानां कुजद्वन्द्वकुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्साङ्गं महोरस्कं वनमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम्। अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्धते। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जाने वल्लकी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्णगोविन्द हे रामनारायण श्रीपते वासुदेवाचिते श्रीनधे। अच्युतानन्द हे माधवाधोक्षजा द्वारका नायका द्रौपदी रक्षका। राक्षसोक्षोभितः सीतया शोभितः दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितः अगस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषितं केशिहा कंसकृद्वंशिकावादकः। पूतना कोपकः सूरजाखेलनः बालगोपालकः पातु मां सर्वदा। विद्युतो प्रस्फुरद्वाससं प्रावृद्बोधवत् प्रोलसद्विग्रहं वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वार्याक्षं भजे। कुञ्चितैः कुण्डलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। मधुराष्टकम्। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपतेरखिलं मधुरं। वेणुर्मधुरः रेणुर्मधुरः पाणि मधुरः पादौ मधुरौ नृत्यं मधुरं सख्यं मधुरं मधुराधिपतेरखिलं मधुरं। गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं रूपं मधुरं तिलकं मधुरं मधुराधिपतेरखिलं मधुरं। करणं मधुरं तरणं मधुरं हरणं मधुरं स्मरणं मधुरं वमितं मधुरं शमितं मधुरं मधुराधिपतेरखिलं मधुरं। कुब्जा मधुरा माला मधुरा यमुना मथुरा वीची मथुरा सलिलं मधुरं कमलं मधुरं। मधुराधिपतेरखिलं मधुरं गोपी मधुरा लीला मधुरा युक्तं मधुरं भुक्तं मधुरं दृष्टं मधुरं शिष्टं मधुरं मधुराधिपतेरखिलं मधुरं गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा दलितं मधुरं फलितं मधुरं मधुराधिपतेरखिलं मधुरम्. श्री पाण्डुरङ्गाष्टकम्. महायोगपीठे तटे भीमरथ्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. तटिद्वासतं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं तिष्ठकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. प्रमाणं भवाब्धेरिदं मामकानां हितं बह्कराभ्यां धृतो येन तस्मात् विधातुर्वसति धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. स्फुरत्कौस्तुभालङ्कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासं शिवं शान्तमीढ्यं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलक्रान्तगण्डस्थलाङ्गं जपारङ्गबिम्बाधरं कब्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. किरीटज्वलत्सर्वदिक्प्रान्तभागं स्वरेरचितं दिव्यरत्नैरनर्घ्यैः त्रिभङ्गाकृतिं बर्हिमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं. विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेषं दधानं गवां वृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. अजं रुक्मिणी प्राणसञ्जीवनं तं परन्धाम कैवल्यमेकं तुरीयं प्रसन्नं प्रसन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. अजं रुक्मिणी प्राणसञ्जीवनं तं परन्धाम कैवल्यमेकं तुरीयं प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गம். ஸ்ரீ ஆதிசங்கரர் அவருடைய குருநாதர் கோவிந்தர், கிருஷ்ணரும் கோவிந்தர், ரெண்டு பேரையும் வைத்து பஜகோவிந்தம் பஜகோவிந்தம் என்று சொல்லியுள்ளார்கள். பஜகோவிந்தம் பஜ கோவிந்தம் பஜ கோவிந்தம் கோவிந்தம் பஜ மூடமதே சம்பிராப்தே சந்நிஹிதே காலே நஹி நஹி ரட்சதி துக்ரிங்கரணே மூடஜஹீஹி தனாகம கிருஷ்ணா குரு சத்புத்திம் மனசி விதృష్ణாம் யல்லபசே நிஜ கர்மோபாத்தம் வித்தம் தேன வினோதய சித்தம் நாரீஸ்தனபரநாபீதேசம் திருஷ்ட்வா மாகாமோகாவேசம் ஏதன்மாம்சவசாதிவிகாரம் மனசி விசிந்தய வாரம் வாரம் நளினீதளகத ஜலமதிதரளம் தத்வஜ்ஜீவிதமதிசயச்சபலம் வித்திவ்யாத்யபிமானக்ரஸ்தம் லோகம் சோகஹதஞ்ச சமஸ்தம் யாவத்வித்தோபார்ஜனசக்தः தாவன்னிஜபரிவாரோ ரக்தः பశ్చాజ్జీవతి ஜர்ஜரதேஹ வார்த்தாம் கோபி ந பృచ్ఛதி கேஹ யாவத் பவனோ நிவசதி தேஹ தாவத் பృచ్ఛதி குஷலம் கேஹ கதவதி பாயோ தேஹாபாயே பார்யாபிப்யதி தஸ்மின் காயே அர்த்தமனர்த்தம் பாவய நித்யம் நாஸ்தி ததः சுகலேஷ சத்யம் புத்ராதபிதனபாஜாம் பீதி சர்வத்ரைஷா விஹிதா ரீதி பாலஸ்தாவத் கிரீடாசக்தா தருணாஸ்தாவத் தருணீசக்தா விருத்தஸ்தாவத் சிந்தாசக்தா பரே பிரம்மணி கோபி ந சக்தா காதே காந்தா கஸ்தே புத்ரா संसारोऽयमतीव विचित्रः कस्य त्वं कः कुत आयातः तत्त्वं चिन्तय चरिदं भ्रान्त। सत्सङ्गत्वे निस्सङ्गत्वं, निस्सङ्गत्वे निर्मोहत्वं, निर्मोहत्वे निश्चलतत्त्वं, निश्चलतत्त्वे जीवन्मुक्तिः। वयसि गते कः कामविकारः, शुष्के नीरे कः कासारः, क्षीणे वित्ते कः परिवारः, ज्ञाते तत्त्वे कः संसारः। मा कुरु धनजन यौवन गर्वं, हरति निमेषात् कालः सर्वं। मायामयमिदम् अखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा। जनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः। कालः क्रीडति गच्छत्यायुः, तदपि न मुञ्चत्याशा वायुः। का ते कान्ता धनकटचिन्ता, मातुल किं तव नास्ति नियन्ता। त्रिजगति सज्जन सङ्गतिरेका भवति भवार्णवतरणे नौका। जटिलो मुण्डीलुञ्छितकेशः काषायाम्बर बहुकृतवेषः। पश्यन्नपि च न पश्यति मूढो उदरनिमित्तं बहुकृतवेषः। अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं। वृद्धो याति गृहीत्वा दण्डं, तदपि न मुञ्चत्याशा पिण्डम्। अग्रे वह्निः पृष्ठे भानुः, रात्रौ सुबुकसमर्पितजानुः। करतलभिक्षस्तरुतलवासः, तदपि न मुञ्चत्याशा पाशः। कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं। ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन। सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः। सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः। यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता। सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। रथ्याचर्पटविरचितकन्थः पुण्यापुण्यविवर्जितपन्थः। योगी योगविनियोचितचित्तः रमते बालोन्मत्तवदेव। कस्त्वं को वं कुत आयातः का मे जननी को मे तातः इति परिभावय सर्वमसारं सर्वं त्यक्त्वा स्वप्नविचारं। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः। भव समचित्तः सर्वत्वं वाञ्छस्य चिराद्यदि विष्णुत्वं। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं पश्यति कोशम्। आत्मज्ञानविहीना मूढा ये पश्यन्ते नरकनिगूढाः। येयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं। नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं। शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ। सर्वस्मिन्नपि पश्यात्मानं सर्वोत्सोत्सजभेदाज्ञानम्। सुगतः क्रियते रामाभोगः पश्चात् शरीरे रोगः। यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं। प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं याप्यसमेत समाधिविधानं पूर्ववदानं महदवधानं। गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः। सेन्द्रियमानसनियमादेवं द्रक्ष्यसि निजहृदयस्थं देवं। सम्पूर्णम्।